च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे जन्ता च मे धत्ता च मे क्षेमश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे चेरञ्च मे अर्थञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुदिनञ्च मे ऊर्च मे ॐ शान्तिश्शान्तिश्शान् स्मा अरङ्गमामभोजस्य क्षया जन्मथा हापो जनयथा जनः जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरहत्पृणायोगोषितारिषत् आदधिक्राश्चवसा पञ्चकृष्टे सूर्य इव ज्योतिषापस्तताना सहस्रसाश्च तसा भाद्गिर्वा पृणक्तु मध्वासमिमावचागोंसि आपोहि श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय मनोन्मनाय नमः दध्ना स्नपयामि शुक्रमसि ज्योतिरसि तेजोसि देवो वस्तभितोत्पुनः द्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घृतम् मिमिक्षरे घृतमस्य यो निर्घृते श्रितो घृतमुवस्य धाम अनुष्वधमावहमादयस्व स्वाहा घृतम् वृषभ महादेवाय धीमहि यते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्तोषधीः मधुरक्तमुतोषसि मधुमत्पार्थिवगोरजः मधुद्यौरस्तु नः पिता मधुमाह्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वेर्गावो भवन्तु नः यन्मधुनो मधव्यम् परममन्नाद्यम् वीर्यम् तेनाहम् मधुनो मधव्येन परमेणान्नाद्येन परमोन्नादो मधव्योऽसानि मधुना स्नपयम् स्वहवीतु नाम्ने स्वादुर्मित्राय वरुणाय भाजभे बृहस्पतये मधुमाम् अदाभ्यः भूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे सदा शिवो बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगोहसः फलोदकेन स्तपयामि महेरणाय चक्षसे यो विश्वपतमोरधस्तस्य भाजयते हनः उषतेरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जन्मथा हापो जनयथा जनः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दैशुष्यपतमा शिवम् बभूवते धनुः शिवाशरव्याजातवतया नो रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमजागिरिशन्ताभिचाकशीः यामिषङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्कुरुमाहिगुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगो सुमना असत् अध्यवोचदसि वक्ता प्रथमो दैव्योऽभिषक् अहेगुश्च सर्वाञ्जम्भजन् सर्वाश्च असौ यस्ताम्रो अरुण उत बभ्रस्तु मङ्गलः ये चेमागो रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागो असौ यो वसर्पजनेलग्रीभो विलोहितः उतैनम् गोपा अदृशम् नदृशन्नुदहार्यः उतैनम् विश्वाभूतानि च दृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्देभ्यो करम् नमः प्रमुञ्चधन्वनस्त्वमुभयोरार्तिजोर्ज्याम् याश्च ते हस्तैषवः पराता भगवो वपा अवदत्यथनुस्त्वगौ सहस्राख्यसते शुधे निशीर्य शल्यानाम् मुखा शिवो नस्त्वमना भव विज्गन्धनुः कपर्दिनो विशल्यो बाणवागोहुता अनेशन्नस्केशव आभुरस्य निषङ्गतिः याते हेतुर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमजक्ष्मजा परिभुजा नमस्ते अस्त्वायुधाजानादताय धृष्णवे
उभाभ्यामुत ते नमो बाहुभ्याम् तव धन्वने अथो ज इषुधिस्तवारे अस्मन्निधे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनाञ्जय दिशाञ्जपतये नमो नमो वृक्षेभ्यो पशूनाम् पतये नमो नमस्तस्मिञ्जराय त्विषीमते पथीनाम् नमो बभ्रुजाय विव्याधनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् यै जगताम् पतये नमो नमो रुद्राय ददाविने क्षेत्राणाम् पतये नमो नमस्तूताय हन्याय नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नम उच्चैर्षाया क्रन्दयते पत्तीनाम् पतये नमो नमः कृत्स्नवेताय त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो नमो वञ्जते सायूनाम् पतये नमो नमो निचेरवे परिचराजारण्यानाम् पतये नमो नमस्त्रकाविभ्यो सद्भ्यो मुष्णदाम् पतये नमो नमो शिमद्भ्यो नक्तञ्जलद्भ्यः प्रकृन्दानाम् देशिणे गिरिजराजकुलुञ्जानाम् पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम नेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमस्त्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो वो नमो नमस्तभाभ्यस्तभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽष्टपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगौ च वो नमो नमो वृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः भ्यस्तेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीताय जनमस्ताम्राय चारुणाय जनमश्चङ्गाय च पशुपतये जनम उग्राय च नमो अग्रे वधाय च दूरे वधाय जनमो हन्त्रे च हनीयसे च क्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमश्चम्भवे च नमश्चङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय चालाय च नमस्तष्ट्याय च फेण्याय च नमस्य गत्याय च प्रवाह्याय च नम हिरण्याय च प्रबध्याय च नमः किकौशलाय च क्षयणाय च कुलस्तजय च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गःपरेष्ठाय च व्याय च नमः पागोंसव्याय च रजस्याय च नमः सुष्ट्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः सूर्म्याय च नमः पर्ण्याय च वर्णशत्याय च नमो बगुरमाणाय चाभिघ्नते च प्रख्यदते च नमो वह्किरिकेभ्यो नागोहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्मत्केभ्यो हतेभ्यो नम आमीभत्केभ्यः द्रावे अन्धजस्पदे दरिद्रन्नेलोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मारो शाङ्गिञ्जनाममद जाते रुद्रशिवा धनुः विश्वाः भेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसे इमागो रुद्राय तपसे कपर्दिने क्षयद्वीराज प्रभरामहे मतिम् विष्णुम् पुष्टम् ग्रामे अस्मिन्ननादुरम् मृडानो रुद्रोतनो मजस्कृति क्षयद्वीराज नमसा विधेमते यच्छञ्जयोश्च मनुराज जय पिता ततश्चामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकम् मान उक्षन्तमुतमान उक्षितम्
मानोऽवधेः पितरं वातमातरं मृजामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनयेमानाजुषमानो घोषमानो द्वेषुरीरिषः वीरान्मानो रुद्रभामितोऽवधीरुहविष्पन्धो नमसा विधेमते आरात्ते गोघ्न उदपूरुषघ्ने क्षयद्वीराज रक्षाजनो अधिजदेवब्रू यथा जनश्चर्म यच्छद्विबरुहाः सुहिष्टुतं गर्तसदञ्जुबानं मृगन्न भीममुपहत्तुमुग्रम् मृडाचरित्रे रुद्रस्तवानो हन्यन्ते अस्मन्निपबन्धु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तुपरिद्वेषस्य दुर्मजरघायोः अवस्थिरा मघवध्यस्तनुष्वमेढ्भस्तोकायतनयाय मृडया मीढुष्टमशिपतमशिवो न स्तुमना भव परमे वृक्षायुधन्निधाय कृत्यं वसानाय रविनागम् विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगो हेतयोऽन्यमस्मन्निपबन्धुताः सहस्राणि सहस्रधा बाहुगोस्तव हेतयः तासामीशानो भगवः पराचेनामुखाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्या सर्वा अधः क्षमाचराः नीलग्रीवाश्चिदिगण्ठाजवगो रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाचः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानु ये पथाम्बधिरक्षज ईलवृदाज विजुधः ये तीर्थानि प्रचरन्ति सृकावन्दो निषङ्गिणः य एतावन्दश्च भूयागंशश्च दिशो रुद्राविदस्थिरे तेषागंसहस्रजो जने पथन्वानि तन्मसि ये अन्तरिक्षे ये दिवि येषामह्नं वातो वरुषमिषभस्तेभ्यो दश प्राचीर्दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु विष्णो यश्च नोद्वेष्टितं भोजम्भे दधामि त्र्यम्बकञ्जजामहे सुगन्धिं पुष्ट्यवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वाभुवना स्मै रुद्राय नमो अस्तु मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे ॐ शान्तिः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः शरीरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमः पृथिव्यै नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः नमो वाचे याचोदिता याचानुदिता तस्यै नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रगुभ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपदयः पराधुर्माः मन्त्रकृतो मन्त्रपदीन् पराधां वैश्वदेवीं वाचमुत्यासको शिवामतस्ताम् देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विष्णुमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजाये पशूनां भूजा प्राणापानो मृत्योर्मापादं प्राणापानो मामाहाजिष्टं मधुमनिष्ये मधुजनिष्ये मधुवदिष्यामि मधुपतीन् देवेभ्यो वाचमुत्यासको शुश्रूषेण्याम् सम्मा देवा अवन्तु शोभायै पितरो न मदन्तु ॐ शान्तिः पृथिवी शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै
तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 भवे नमो नमः भवे भवे नाति भवे भवस्त्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमो मनोन्मनाय नमः अघोरेभ्यो धघोरेभ्यो सर्वेभ्यः सर्वशर्वेभ्यो अश्वरुद्ररूपेभ्यः तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो गौरीमिमाय सलिलानि दक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषि स्राक्षरा परमे व्योमन् मल्लेश्वर स्वामिने नमः दिव्यपादारविन्दयोः पुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारादि सर्वोपचारान् समर्पयामि अनया सद्यो जातविधानेन यावच्छक्ति ध्यानावाहनादि षोडशोपचार पूजया च भगवान् सर्वात्मकः गंगा पार्वती समेत मल्लेश्वर स्वामी देवता सुप्रीतः सुप्रसन्नो वरदो भवतु एतत्फलं परमेश्वरार्पणमस्तु चतुस्सागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सम्राजञ्च विराजञ्जाभिश्रेयर्याचनो गृहे लक्ष्मीराष्ट्रस्य जामुखे तजामाचगोन्तृजामसि मल्लेश्वर स्वामिने नमः आनन्दकर्पूर द्विजमङ्गल नीराजनं दर्शयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि नमः पार्वतीपतये हर हर महादेव हर महादेव